आदिदेवोऽसि देवानाम् ऐश्वर्याय त्वमीश्वरः। आदिकर्तासि भूतानां देवदेवो दिवाकरः। जीवनः सर्वभूतानां देवगन्धर्वरक्षसां मुनिकिन्नरसिद्धानां तदैवोरगपक्षिणाम्। त्वब्रह्म त्वं ब्रह्मदेवत्वं विष्णुत्वं प्रजापतिः। वायुरिन्द्रश्च सोमश्च विवस्वान् वरुणस्तथा। त्वं कालसृष्टिकर्ता च हर्तभर्ताधा प्रभुः। सरितः सागरशैला विद्युदिन्द्रधनूंषि च। प्रलयप्रभवश्चैव वक्त्या वक्तः सनातना। ईश्वरात् परतो विद्या विद्याय परतः शिवा। शिवतत्पतो देवत्वमेव परमेश्वरा। सर्वतः पाणिपादान्तः सर्वतोक्षिशिरोमुखा। सहस्रांशु सहस्रास्य सहस्रचरणेक्षणा। भूतादिर्भूर्भुवस्वश्च महसत्यं तपोजनः। प्रदीप्तं दीपनं दिव्यं सर्वलोकप्रकाशकं। दुर्निरीक्षं सुरेन्द्राणां यद्रूपं तस्य ते नमः। सुरसिद्धगणैर्भुष्टं भृग्वित्रिपुलहादिभिः स्तुतं परमव्यक्तं यद्रूपं तस्य ते नमः। वेद्यं वेदविदां नित्यं सर्वज्ञानसमन्वितं। सर्वदेवादिदेवस्य यद्रूपं तस्य ते नमः। विश्वकृद्विश्वभूतं च वैश्वानरसुरार्चितं। विश्वस्थितमुच्यन्त्यं च यद्रूपं तस्य ते नमः। परं यज्ञात् परं वेद परं लोकात् परं दिवः। परमात्मेत्यभिख्यातं यद्रूपं तस्य ते नमः। अविज्ञेयमनालक्ष्य मद्यानगतमव्ययम्। अनाधिनिधनं चैव यद्रूपं तस्य ते नमः। नमो नमः कारणकारणाय। नमो नमः पापविमोचनाय। नमो नमस्ते दितिजरार्धनाय। नमो नमो रोगविमोचनाय। नमो नमः सर्ववरप्रदाय। नमो नमः सर्वसुखप्रदाय। नमो नमः सर्वधनप्रदाय। नमो नमः सर्वमतिप्रदाय। इति श्री ब्रह्मपुराणे ब्रह्मकृत सूर्यस्तुति सम्पूर्णम्। आदिदेवोऽसि देवानाम् ऐश्वर्याय त्वमीश्वरः। आदिकर्तासि भूतानां देवदेवो दिवाकरः। जीवनः सर्वभूतानां देवगन्धर्वरक्षसां मुनिकिन्नरसिद्धानां तदैवोरगपक्षिणाम्। त्वब्रह्म त्वं ब्रह्मदेवत्वं विष्णुत्वं प्रजापतिः। वायुरिन्द्रश्च सोमश्च विवस्वान् वरुणस्तथा। त्वं कालः सृष्टिकर्ता च हर्तभर्ताधा प्रभुः। सरितः सागरशैला विद्युदिन्द्रधनूंषि च प्रलयप्रभवश्चैव वक्त्या वक्तः सनातना। ईश्वरात् परतो विद्या विद्याय परतः शिवा। शिवतत्पतो देवत्वमेव परमेश्वर। सर्वतः पाणिपादान्तः सर्वतोक्षिशिरोमुखः। सहस्रांशु सहस्रास्य सहस्रचरणेक्षणा भूतादिर्भूर्भुवस्वश्च महसत्यं तपोजनः। प्रदीप्तं दीपनं दिव्यं सर्वलोकप्रकाशकं दुर्निरीक्षं सुरेन्द्राणां यद्रूपं तस्य ते नमः। सुरसिद्धगणैर्भुष्टं भृग्वित्रिपुलहादिभिः स्तुतं परमव्यक्तं यद्रूपं तस्य ते नमः। वेद्यं वेदविदां नित्यं सर्वज्ञानसमन्वितं सर्वदेवादिदेवस्य यद्रूपं तस्य ते नमः। विश्वकृद्विश्वभूतं च वैश्वानरसुरार्चितं विश्वस्थितमुच्यन्त्यं च यद्रूपं तस्य ते नमः। परं यज्ञात् परं वेद परं लोकात् परं दिवः परमात्मेत्यभिख्यातं यद्रूपं तस्य ते नमः। अविज्ञेयमनालक्ष्य मज्जानगतमव्ययम् अनाधिनिधनं चैव यद्रूपं तस्य ते नमः। नमो नमः कारणकारणाय नमो नमः पापविमोचनाय नमो नमस्ते दितिजरार्धनाय नमो नमो रोगविमोचनाय नमो नमः सर्ववरप्रदाय नमो नमः सर्वसुखप्रदाय नमो नमः सर्वधनप्रदाय नमो नमः सर्वमतिप्रदाय। इति श्री ब्रह्मपुराणे ब्रह्मकृत सूर्यस्तुति सम्पूर्णम्। आदिदेवोऽसि देवानाम् ऐश्वर्याय त्वमीश्वरः। आदिकर्तासि भूतानां देवदेवो दिवाकरः। जीवनः सर्वभूतानां देवगन्धर्वरक्षसां मुनिकिन्नरसिद्धानां तदैवो रगपक्षिणाम्। त्वब्रह्मत्वं ब्रह्मदेवत्वं विष्णुत्वं प्रजापतिः वायुरिन्द्रश्च सोमश्च विवस्वान् वरुणस्तथा। त्वं कालः सृष्टिकर्ता च हर्तभर्ताधा प्रभुः। सरितः सागरशैला विद्युदिन्द्रधनूंषि च प्रलयप्रभवश्चैव वक्त्या वक्तः सनातना। ईश्वरात् परतो विद्या विद्याय परतः शिवा। शिवतत्पतो देवत्वमेव परमेश्वर। सर्वतः पाणिपादान्तः सर्वतोक्षिशिरोमुखः। सहस्रांसु सहस्रास्य सहस्रचरणेक्षणा भूतादिर्भूर्भुवस्वश्च महसत्यं तपोजनः। प्रदीप्तं दीपनं दिव्यं सर्वलोकप्रकाशकं दुर्निरीक्षं सुरेन्द्राणां यद्रूपं तस्य ते नमः। सुरसिद्धगणैर्भुष्टं भृग्वित्रिपुलहादिभिः स्तुतं परमव्यक्तं यद्रूपं तस्य ते नमः। वेद्यं वेदविदां नित्यं सर्वज्ञानसमन्वितं सर्वदेवादिदेवस्य यद्रूपं तस्य ते नमः। विश्वकृद्विश्वभूतं च वैश्वानरसुरार्चितं विश्वस्थितमुच्यन्त्यं च यद्रूपं तस्य ते नमः। परं यज्ञात् परं वेद परं लोकात् परं दिवः परमात्मेत्यभिख्यातं यद्रूपं तस्य ते नमः। अविज्ञेयमनालक्ष्य मद्यानगतमव्ययम् अनाधिनिधनं चैव यद्रूपं तस्य ते नमः। नमो नमः कारणकारणाय नमो नमः पापविमोचनाय नमो नमस्ते दितिजराधनाय नमो नमो रोगविमोचनाय नमो नमः सर्ववरप्रदाय नमो नमः सर्वसुखप्रदाय नमो नमः सर्वधनप्रदाय नमो नमः सर्वमतिप्रदाय। इति श्री ब्रह्मपुराणे ब्रह्मकृत सूर्यस्तुति सम्पूर्णा।